हरि ओम। वैयाकरणभूषणसारे अग्रे किमपि चर्च्यते। वैयाकरणाः स्फोटवादिनः। स्फोटवादः तेषां मुख्यः सिद्धान्तः। तत्र स्फोटस्य वाचकत्वं स्वीक्रियते। स्फुटत्यर्थो अस्मात् असौ स्फोटः, अर्थात जिससे अर्थ स्फुटित होता है, अर्थ प्रकट होता है, अर्थ की अभिव्यक्ति होती है, उसे स्फोट कहा गया है। अर्थाभिव्यक्ति ही कस्मात् भवति? शब्दात्। अर्थ की अभिव्यक्ति शब्द से होती है, अतः स्फोट का मतलब है शब्द, बुद्धिस्त शब्द, बौद्ध शब्द। वैयाकरण मत में वाक्य स्फोट को ही अंतिम रूप से मान्यता दी गई है, उसी को वाचक कहा गया है, वाक्य स्फोट को ही। वस्तुतः वाक्य से ही निराकांक्ष अर्थ की उपलब्धि होती है। वाक्यादेव निराकांक्षितार्थः उपलभ्यते, अतः वाक्यस्फोटस्यैव मुख्य रूपेण वाचकत्वं स्वीक्रियते वैयाकरणैः। वस्तुतः वैयाकरणाः वाक्यवादिनः एव, किन्तु वाक्यस्य अन्वाख्यानाय पदानि कल्प्यन्ते। पदेषु च प्रकृतिप्रत्ययौ कल्प्येते। तत्तु शास्त्रीय प्रक्रिया निर्वाहाय क्रियते। वस्तुतः वाक्यार्थबोधस्तु वाक्यादेव भवति, शाब्दबोधस्तु वाक्यादेव भवति। वैयाकरणानां मते शब्दः इत्युक्ते वाक्यमेव भवति, अतः वाक्यवादिनः एव वैयाकरणाः भवन्ति। किन्तु वाक्यान्वाख्यानाय पदादिकल्पनायै पदानि साध्यन्ते, अतः पदज्ञाः ते उच्यन्ते। तथापि वस्तुतः वाक्यवादिनः एव। तत्र वाक्यस्फोटस्य मुख्यवाचकत्वम् इति पूर्वमुक्तम्। असौ स्फोटः अष्टधा भवति, अष्टविधः भवति। वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः, वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोटश्च इति। तत्र स्फोट एव शब्दात्मक ब्रह्मरूपः। स एव वर्णादिरूप व्यंजक भेदात् तत्तत् संज्ञाम्, अर्थात वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, अखण्डपदस्फोटः, अखण्डवाक्यस्फोटः, वर्णजातिस्फोटः, पदजातिस्फोटः, अखण्डवाक्यजातिस्फोटः, वाक्यजातिस्फोट इत्यादि रूपेण संज्ञां से लभते। अन्ये स्फोटास्तु, अर्थात वाक्यस्फोटात् अतिरिक्ताः अन्ये स्फोटास्तु शास्त्रीय कार्य निर्वाहकाः कल्पितान्वय व्यतिरेकाभ्यां कल्पितार्थवन्त एव। तत्र वाक्येषु पदकल्पना, पदेषु प्रकृति प्रत्यादि कल्पना इति प्रकृतिस्फोट प्रत्ययस्फोटौ एव अत्र वर्णस्फोट शब्देन उच्यते। वाक्यस्फोटे पदस्य कल्पना भवति अन्वय व्यतिरेकाभ्याम्, अथ च पदेषु प्रकृति प्रत्यय अर्थात प्रकृति रूप भागस्य प्रत्यय रूप भागस्य अपि कल्पना क्रियते। तौ एव प्रकृति प्रत्ययौ एव प्रकृतिस्फोट प्रत्ययस्फोटौ
इति यद्यपि वक्तुं शक्यते तथापि तयोः उभयोः सामुदायिकरूपेण नाम अस्ति वर्णस्फोटः। अर्थात् यदि प्रकृतेः स्फोटत्वं साध्यते तत् प्रकृतिस्फोटः इत्युक्ते वर्णस्फोटः। प्रत्ययस्य यदि वाचकत्वं साध्यते तदानीं प्रत्ययस्फोटोऽपि वक्तुं शक्यते, किन्तु तस्य सामूहिकरूपेण नाम वर्तते वर्णस्फोटः। अर्थात् वर्णस्फोटशब्देन प्रकृतिप्रत्ययौ अत्र गृह्येते, न तु ककारादिवर्णाः अत्र गृह्यन्ते, अपि तु प्रकृतिप्रत्ययौ एव वर्णस्फोटशब्देन गृह्येते इति अत्र ज्ञेयम्। तत्र वाक्ये क्रियाया एव मुख्यत्वं भवति, यतोहि वैयाकरणाः क्रियाप्राधान्यं स्वीकुर्वन्ति, शाब्दबोधे क्रियायाः प्राधान्यं तेषां भवति। अतः क्रिया एव अर्थात क्रिया येन शब्देन यादृशेन शब्देन उच्यते सः शब्दः अपि क्रियावाचकः सन् उपतिष्ठते। स च शब्दः पारिभाषिकरूपेण धातुशब्देन धातु इति नाम्ना ज्ञायते। अर्थात क्रियाबोधकः धातुः भवति। क्रियाया प्राधान्यं भवति सर्वत्र इत्युक्ते वाक्ये। अतः धातोः एव प्राधान्यात् धातु एव अत्र अस्मिन् प्रकरणे पूर्वं चर्च्यते। तस्य धातोः कोऽर्थः, तस्य धातोः कस्मिन्नर्थे शक्तिः, स धातुः कस्मिन्नर्थे शक्तः, धातोः अनन्तरं ये प्रत्ययाः समायान्ति तेषां प्रत्ययानां कोऽर्थः, तेषां प्रत्ययानां कस्मिन्नर्थे शक्तिः, ते प्रत्ययाः कस्मिन्नर्थे शक्ताः भवन्ति इति अत्र अस्मिन् धात्वर्थ प्रकरणे चर्च्यते। तत्र कारिका वर्तते धात्वर्थ प्रकरणे कौण्डभट्टस्य फलव्यापारयोर्धातुः आश्रयेतु तिङः स्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम्। फलव्यापारयोर्धातुः आश्रयेतु तिङः स्मृताः फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम्। एषा कारिका अस्य प्रकरणस्य बीजं स्थापयति, अस्य धात्वर्थ प्रकरणस्य बीजं स्थापयति। अस्मिन् प्रकरणे यत् किमपि विवेचनम् अस्ति तस्य सर्वस्य अपि अर्थस्य मूलरूपेण बीजरूपेण संक्षिप्तरूपेण अत्र सर्वं कथनं जातम् अस्ति अस्यां कारिकायां। फलव्यापारयोः धातुः, अत्र फलव्यापारयोः इति सप्तम्यन्तं पदं, धातुः इति प्रथमान्तं पदम्। एवम् आश्रयेतु तिङः स्मृताः इत्यत्र आश्रय इति सप्तम्यन्तं पदं, तिङः इति प्रथमा बहुवचनान्तं पदं, स्मृताः इत्यपि बहुवचनान्तम्। अत्र पूर्वार्धस्य अस्य कारिकायाः पूर्वार्धस्य अस्य पूर्वम् अन्वयः कार्यः। फलव्यापारयोः धातुः स्मृतः। अत्र मूलकारिकायां स्मृताः इति बहुवचने लिखितं, किन्तु धातुः इति एकवचननिर्देशात्
एक वचने धातुरिति कथनात् स्मृता इति पदस्य एक वचनेन एक वचन रूपेण विपरिणामो विधेयः। अतः फल व्यापारयोः धातुः स्मृतः। फल व्यापारयोः इति सप्तमी, तस्या सप्तम्याः कोऽर्थः, सा सप्तमी कस्मिन् अर्थे प्रयुक्ता। अतः इदानीं वक्तव्यं सा सप्तमी विषय सप्तमी। फल व्यापारयोर विषये धातुः स्मृतः। अत्र वाच्यवाचक भाव संबंधः। धातु धातोः फल व्यापारयोर मध्ये च वाच्यवाचक भाव संबंधः। अर्थात फल व्यापार वाच्यता निरूपित वाचकतावान धातुः फल व्यापारो वाच्यौ। वाच्यौ इत्युक्ते अर्थौ अर्थभूतौ। वाच्य शब्द से अर्थ है अर्थ। अर्थ इति अर्थ इत्यस्य कृते वाच्यम इति पदम। वाचक इति च शब्दस्य कृते यतो ही शब्द है अर्थम वक्ति। शब्द है अर्थम वक्ति, अतः शब्द है वाचक है, अर्थश्च वाच्य है। इदानीमत्र धातु इति शब्दः क्रियावाचक है, धातु इति शब्दः तस्य वाच्यं किम् इति प्रश्ने उच्यते फल व्यापारौ धातुवाच्यौ। फल व्यापारौ धातुवाच्यौ अर्थात धातोः शक्ति ही फले व्यापारे च विद्यते। अत्र प्राचीनाः वैयाकरणाः वदन्ति यत् फले व्यापारे च धातोः खण्डशः शक्तिर्वर्तते। यथा एकवृन्तगतफलद्वय न्यायेन, यथा एकस्मिन्नेव वृन्ते फलद्वयं भवति तत्र एकस्यैव वृन्तस्य फलद्वय शक्तिः तथैव एकस्य एव धातोः फले व्यापारे च खण्डशः शक्तिर्वर्तते। अतः फल व्यापारयोः वाचकः धातुः इत्यर्थो लभ्यते। एवं वक्तुं शक्यते फल व्यापार वाच्यता निरूपित वाचकतावान धातुः अथवा धातु निष्ठ वाचकतावान धातुनिष्ठ वाचकता निरूपित वाच्यतावन्तौ फल व्यापारौ। अर्थात कहने का भाव ये है कि धातु की शक्ति फल और व्यापार में दोनों में खंडशः शक्ति है। एक ही धातु की शक्ति फल में भी है और व्यापार में भी है। तो कहा एक ही शब्द धातु दो अर्थों को कैसे कहेगा? तो कहा जैसे एक वृंतगत फलद्वयन्या, एक ही वृंत में दो फल जैसे लगते हैं। जैसे केलों को देखिए, एक ही वृंत में कई फल लगे हुए हैं। तो जैसे एक वृंत में कई फल लग सकते हैं, दो फल लग सकते हैं, वैसे ही एक ही धातु की फल में भी और व्यापार में भी खंडशः शक्ति है, पृथक्शः शक्ति है। अथवा नव्य वैयाकरण जो हैं वो कहते हैं कि फल विशिष्ट व्यापार में या व्यापार विशिष्ट फल में धातु की शक्ति है पृथक पृथक। अर्थात फल विशिष्ट व्यापार या व्यापार विशिष्ट फल में शक्ति है, ऐसा ये दोनों में मतभेद है। चलिए उसकी चर्चा आगे की जाएगी। तो फल व्यापारयोः वाचकः धातुः स्मृतः। आश्रये तु तिङ् स्मृताः। तिङ् है धातोः पश्चात ये तिङ् प्रत्ययाः समायान्ति तिप् तस् जी इत्यादयः।
तेषां कोऽर्थः ते च तिङ् प्रत्ययाः कस्मिन्नर्थे शक्ता भवन्ति तेषां प्रत्ययानां कस्मिन्नर्थे शक्तिर्विद्यते इति प्रश्ने उच्यते अस्यां कारिकायां द्वितीय चरणे आश्रये तु तिङः स्मृताः तिङः आश्रये स्मृता अत्र आश्रय इति सप्तमी अपि विषय सप्तमी एव आश्रय विषये तिङः शक्तिर्विद्यते आश्रय कस्याश्रयः आश्रय इति शब्देन कस्य ग्रहणं स्यात् कस्याश्रयः इदानीं पूर्वं धात्वर्थरूपेण फलव्यापारौ उक्तौ अतः तयोरेव अत्र ग्रहणं कार्यं फलाश्रयः व्यापाराश्रयश्च तिङर्थः फलाश्रयः अर्थात् फलस्य आश्रयः फलं यत्र तिष्ठति व्यापाराश्रयः व्यापारश्च यत्र तिष्ठति व्यापारः कुत्र तिष्ठति व्यापारश्च कर्तरि तिष्ठति यतोहि कर्ता एव व्यापारं करोति खलु अतः कर्तरि एव व्यापारस्तिष्ठति अतः कर्ता एव व्यापाराश्रयः तत्र व्यापाराश्रय इत्यत्र व्यापार इत्यर्थस्तु धातुलभ्य अतः आश्रय इत्येव शिष्यते एवमेव फलमपि धातुलभ्यम् अतः तस्य आश्रय एव तिङर्थः अतः उच्यते आश्रय तु तिङः स्मृताः तो व्यापाराश्रय इत्युक्ते कर्ता फलाश्रय इत्युक्ते कर्म अतः तिङः शक्ति कर्तरि विद्यते कर्मणि वा विद्यते कर्तरि तिङः शक्ति विद्यते अर्थात तिङ प्रत्ययस्य अर्थः कर्ता भवति कदाचित् कदाचित् च कर्म अर्थ भवति यथा कर्मणि लकारे कृते सति तत्स्थाने तिबादेशे कर्म अर्थः प्रत्ययस्य लकारस्य वा एवं अग्रे वक्ष्यते एवमेव कर्तरि लकारे कृते सति कर्ता एव तिङर्थः इत्यपि अग्रे वक्ष्यते तो इदानीम् एतत् बीजरूपेण कथनं जातं यत् तिङः शक्तिः आश्रये आश्रय इत्युक्ते फलाश्रये व्यापाराश्रये अर्थात् फलाश्रये व्यापाराश्रये इत्युक्ते आश्रयमात्रं तिङस्य अर्थः इत्युक्ते कर्ता कर्म च अर्थात् कर्तरि कर्मणि तिङः शक्तिर्विद्यते तत्र फलव्यापारौ उभौ अपि धात्वर्थभूतौ एकस्य एव धातोः फलं व्यापारस्यति उभौ अर्थौ इति पूर्वम् उक्तं तयोर्मध्ये उभयोर्मध्ये फलव्यापारयोर्मध्ये कस्य प्राधान्यं भवति एकस्मिन् वाक्ये एकस्यैव प्राधान्यम् इत्युक्ते विशेष्यत्वं सम्भवति द्वयोः विशेष्यता न भवति विशेष्यभूतं तु एकमेव भवति अन्यत्तु विशेषणं भूत्वा तत्र अन्वेति अतः फलव्यापारयोः उभयोः धात्वर्थत्वेपि उभयोः विशिष्यता न संभवति अतः तयोर्मध्ये कस्य प्राधान्यम् इति प्रश्ने उच्यते फले प्रधानं व्यापारः फलापेक्षया वा व्यापारस्य एव प्राधान्यं व्यापारस्य प्राधान्यं यतोहि व्यापारः धात्वर्थोऽपि सन् धात्वर्थफलं जनयति यतोहि यद्यपि फलं धात्वर्थः तथापि धात्वर्थ व्यापारेण व्यापारात् तस्य जननं भवति व्यापारात् जन्यते तत्फलम् अतः फलं प्रधानं न भवति
व्यापार एव प्रधानं भवति, व्यापारस्य एव प्राधान्यं भवति। अतः उच्यते फले प्रधानं व्यापारः। क्वचित् एवमपि भवति फले अप्रधानं व्यापारः। यदि कर्मवाच्यं वाक्यं प्रयुज्यते, कर्मणि लकारः क्रियते, तदानीं फलस्य प्राधान्यं भवति, तत्र फले अप्रधानं व्यापारः, पूर्वरूप संधि। अतः फले प्रधानं व्यापारः। तिङर्थस्तु विशेषणम्, और तिङर्थश्च, तिङर्थ इत्युक्ते कर्ता कर्म आश्रय रूपम्, अथ च संख्या कालश्चापि तिङ अर्थः, तिङाम् अर्थः। संख्याया बोधोपि तिङ प्रत्ययैः एव कार्यते, अथ च कालस्यापि बोधः तिङ प्रत्ययैः एव कार्यते। अतः कर्तृ कर्मणोः अन्यतरः, अर्थात कर्ता कर्म वा तिङर्थः, अथ च संख्या कालश्चापि तिङर्थः एव। अतः कर्तृकर्म संख्या कालाः तिङर्थाः। तेषां च तिङर्थानाम् अपि विशेषणता भवति, विशेषण बन जाते हैं वो। व्यापार ही विशेष्य है, व्यापार ही मुख्य होता है, फल उसमें विशेषण बन जाता है। संख्या कर्ता या कर्म की विशेषण बन जाती है, काल व्यापार का विशेषण बन जाता है, फल भी व्यापार का विशेषण बन जाता है। इसलिए व्यापार ही प्रधान है, इसलिए फल भी विशेषण हुआ और ये आपका तिङर्थ भी विशेषण हुआ। इसीलिए लिखा तिङर्थस्तु विशेषणम। फल व्यापारयोर धातुराश्रयेतु तिङ स्मृताः, फले प्रधानम व्यापारस्तिङर्थस्तु विशेषणम। इस कारिका का संक्षिप्त रूप से ये अर्थ यहाँ पर बताया गया। ज़्यादा बड़ा ये वीडियो मेरे इस फोन में आ नहीं पाता है, इसलिए इसको 23 मिनट से कम ही रखना पड़ता है। इसको यहाँ शॉर्ट में करके अगले एपिसोड में फिर चलेंगे।